व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्न स्फटिकरुचिरे पुण्डरीके निषण्णः अमलाश्रीरमृतविशदैरंशभुत्प्लावयन्माम् आविर्भूयात्तनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्य इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। भूवादयो धातवः इति सूत्रस्य व्याख्यानं साम्प्रतं प्रचलति। पूर्वदिने तत्र विचारः सञ्जातः यत् उपसर्गाः कीदृशाः सन्ति तत्र उक्तं क्रियाविशेषकः उपसर्गः क्रियां विशिष्णष्टि। तत्र शंका कृता चेत् उपसर्गाः अर्थविशेषं तत्र कश्चन विघ्नः समागतः आसीत्। अधुना उच्यते यत् तत्र एवं भूताः केचन उपसर्गाः येषां तस्मिन् धातौ तत्र कश्चन विशिष्टः अर्थः नास्ति। यथा तत्र इङ्गध्ययने धातु इकस्मरणे धातुः तत्र धात्वर्थः एव तत्र प्रतीयते, तथापि अधिपूर्वः तत्र इङ् धातुः इक धातुश्च प्रायः किं तत्र नित्यं प्रयुज्यते। फलतः तत्र उपसर्गाः विशेषकाः इति कथनस्य कः आशयः इत्यस्मिन् विषये भाष्यकारेण समाहितं। यतोहि अधि अन्यत्र उपरि भावे अर्थे वर्तते, अत्र उपरि भावः अर्थात्रापि भवति। इङ्गध्ययने धातोः प्रयोगः तत्रैव भवति यत्र विधिपूर्वकाध्ययनस्य स्थितिर्वर्तते। एवं विधिपूर्वक स्मरणस्य यत्र स्थितिर्वर्तते तत्र एक स्मरणे धातोः प्रयोगः भवति। फलतः तत्रापि कश्चन विशिष्टः अर्थः भवत्येव इति उपसर्गाः क्रियाविशेषकाः उपसर्गाः इति यत् कथनं वर्तते तत् समीचीनमेव इति विचार्यते। अधुना तत्र भिन्नः विचारः आयाति। अत्र कश्चन एवं भूतः धातुः यत्र धातोः यः अर्थः तस्मात् विपरीतः कश्चन अर्थः तत्र उपतिष्ठति। यथा अत्र स्थागतिनिवृत्तौ धातुः स्थागतिनिवृत्तौ धातोः तत्र तिष्ठति इत्यनेन स्थिरो भवति इति तस्य अर्थः भवति। एवमेव यदा प्र इति उपसर्गः भवति तदा प्रतिष्ठते। अत्र तत्र समप्रविभ्यः स्थ सूत्रेण अत्र आत्मनेपदं संतिष्ठते प्रतिष्ठते वितिष्ठते। अत्र प्रतिष्ठते इत्यस्य अर्थः भवति गच्छति। तर्हि अत्र विपरीतः अर्थः आगच्छति। तिष्ठति गतिनिवृत्ति प्रतिष्ठते गति। अनेन ज्ञायते यत् धातोः कश्चन एकः एव अर्थः भवितुमर्हति। कः अर्थः अत्र तस्य भवतु
यह प्रसिद्धार्थः का गति निवृत्ति, किंतु प्र इति उपसर्ग संयोगे सति अत्र तत्र गति अर्थः गम्यते। अनेन ज्ञायते यद् धातोः यः अर्थः सः गति निवृत्ति रूपः अर्थः, प्र इत्यस्य यः अर्थः सः अत्र तत्र गतिरूपः अर्थः स प्र इत्यस्य वर्तते इति वक्तुं शक्यते। अतः अत्र उपसर्गोऽपि तत्र क्रियावचनः भवितुमर्हति इति मत्वा अत्र भाष्यकारः विचारयति। यह तर्हि व्यक्तम अर्थांतरे गम्यते, अर्थांतरम गम्यते, तिष्ठति प्रतिष्ठते। यत्र व्यक्तम अर्थांतरम, व्यक्तम स्पष्टतया, अन्यत्र तु तथा न दृश्यते। यथा गम धातु गच्छति, आगच्छति, प्रतिगच्छति, अनुगच्छति, उपगच्छति, अत्र सर्वत्र गमनार्थः तत्र अनिश्चितः वर्तते, किंतु अत्र तथा नास्ति, विपरीतार्थो गम्यते। तिष्ठति प्रतिष्ठति, तिष्ठति इति ब्रज क्रियायाः निवृत्ति, ब्रज क्रिया निवृत्ति विषयः अर्थः अत्र गम्यते। प्रतिष्ठे इत्यत्र ब्रज क्रिया गम्यते। ते मन्यामहे उपसर्गकृतमेतत् येनात्र ब्रज क्रिया गम्यते, अत्र ब्रज क्रिया गम्यते इत्यर्थः यः अत्र भवति सः तत्र प्र इत्यस्य भवति। उपसर्गकृतमेतत् अर्थविशेषस्य उपस्थितिः इति वक्तुं शक्यते। एतस्य विषये समाधानं वदति भाष्यकारः स्वयमेव। प्रोयं दृष्टापचारः आदिकर्मणि वर्तते। प्रो इति अयम् उपसर्गः दृष्टापचारः, एतस्य तथा प्रयोगः दृष्टः, दृष्टः अपचारः प्रयोगः यस्य सः दृष्टापचारः। कुत्र वर्तते? आदिकर्मणि वर्तते। आदिकर्म इत्यस्य किं तात्पर्यम्? दीर्घकाल व्यासक्तायाः कट्टाद्युत्पादन क्रियायाः आरंभकाल विशिष्टः अंशः आदिकर्म। तात्पर्यं किम्? आरंभकाल विशिष्टः अंशः, आरंभकाल विशिष्टांशः आदिकर्म भवति कस्याचिदपि क्रियायाः। तात्पर्यं किम्? प्र इति आरंभकाल विशिष्टम अंशम द्योतयति, तदेव आदिकर्म। अयं प्र इति उपसर्गः आदिकर्मणि अर्थात् कस्याचिदपि क्रियायाः आरंभकाल विशिष्टांशस्य बोधको भवति। न चेदं नास्ति। अत्र अयम् आदिकर्म रूपः अर्थः नास्ति इति न वक्तुं शक्यते। चेत् भवान् कथयति यत् स्थागत निवृत्तार्थे ब्रजक्रिया निवृत्ति विषये तत्र दृष्टः वर्तते, तस्य ब्रजक्रियारूपः अर्थः न भवितुमर्हति, तन्नोचितम्। यतोहि अयं नियमः प्रसिद्धः बहुर्थाः अपि धातवो भवन्ति। धातूनाम् अनेके अर्थाः। तद् यथा अत्र वप धातु, वप बीज संतापने अयं धातु वर्तते। तो अयं धातु बीज संतापने अर्थे अपि दृष्टः वर्तते। वपिः प्रकीर्णे दृष्टः। प्रकीर्णं नाम बीज संतापनं, बीज वपनार्थे वर्तते। अधुनापि तथैव तस्य प्रयोगः भवति। बीजं वपति
हिंदी भाषायां बीज बोता है इत्यरूपेण तत्र प्रसिद्धे वर्तते। एवमेव छेदने अर्थेपि तस्य वप धातोः प्रयोगः वर्तते। केशश्रमश्रु वपति इति नापितः केशश्रमश्रु वपति। अत्र केश छेदनादि विषयेपि तस्य वप धातोः प्रयोगः वर्तते। एवं एक एव चर धातु विचरन्ति जनाः चरन्ति जनाः गावः चरन्ति तत्र भक्षणे चर गति भक्षणे चर धातु गत्यर्थे वर्तते भक्षणे वर्तते। देवाः इत्थं भूतं चरन्ति आचरण विषये भी वर्तते आचार्य विषये भी वर्तते। एवं रीत्या धातवः अनेकान् अर्थान् कथयन्ति। एवं ईड धातु ईड सुतौ ईड धातु ईट्टे इति भवति। ईड धातु स्तुति अर्थे वर्तते प्रेरणार्थे वर्तते याच्या अर्थे वर्तते। ईडी स्तुति चोदनायांचासु दृष्टा स्तुत्यर्थे प्रेरणार्थे याच्यार्थे वर्तते। यथा प्रेरणा विषये तस्य प्रयोगः भवति अग्निरवा इतो वृष्टिमेट्टे अत्र प्रेरणा वर्तते। मरुतो मुतश्चावयन्ति एवं रूपेण तत्र प्रेरणार्थे अत्र ईड धातुः वर्तते। एवमेव तत्र क्री धातु प्रादुर्भावे भी अर्थे वर्तते निर्बलीकरणार्थे चापि वर्तते। पृष्ठं कुरु पादौ कुरु पृष्ठं कुरु इत्यत्र अभूत प्रादुर्भावे अर्थे पादौ कुरु इत्यत्र प्रक्षालनार्थे निर्बलीकरणार्थे उन्मृदानेति गम्यते। निरीक्षणे चापि वर्तते निरीक्षणार्थे भी वर्तते। कटे कुरु घटे कुरु अरे कटे दृष्टिं कुरु घटे दृष्टिं कुरु अर्थात कटं पश्यतु घटं पश्यतु इत्यर्थः। अश्मानमितः कुरु अर्थात स्थापय स्थापनार्थे वर्तते। अश्मानं पाषाणं इतः कुरु अर्थात अत्र स्थापय। यथा एते सर्वे धातवः भिन्नेषु भिन्नेषु अर्थेषु प्रसिद्धाः सन्ति तथैव अयं स्थागति निवृत्तौ अस्था इति धातुरपि तत्र यथा गति निवृत्तिम् अर्थं कथयति तथैव ब्रज क्रियाम् अपि कथयति। अतएव भाष्यकारः कहते एवं इहापि तिष्ठतिरेव ब्रज क्रियायां क्रियामाह तिष्ठतिरेव ब्रज क्रियायाः निवृत्तिम् आह। फलतः अत्र न कश्चन दोषः भवति। यदा धातवः अनेकार्थाः तदस्था धातुः अपि ब्रजक्रिया रूपोऽपि अर्थः वर्तते ब्रजक्रिया निवृत्ति रूपोऽपि अर्थः भवति। एवं रीत्या एतस्य विषयस्य समाधानं भवति। कश्चन अपरोऽपि विचारः वर्तते अयं तर्हि दोषः अस्ति भवति विद्यतीनां धातुत्वम् अस्ति भवति विद्यते अर्थात सत्तार्थकाः ये धातवः सन्ति तत्र क्रियावाचकत्वं कथं वर्तते। केवलं सत्ता मात्रं प्रतीयते सत्तानां स्थितिः काचन चेष्टा न भवेत् तत्र यतोहि तत्र पुनः पूर्वं तत्र क्रिया विषये उक्तमासीत् का पुनः क्रिया ईहा का पुनः ईहा चेष्टा का पुनः चेष्टा व्यापारः। तत्र व्यापार न भवति तत् अस्ति भवति विद्यते कश्चन व्यापारः न प्रतीयते। तो व्यापारस्य तत्र अभावात्
व्यापारवाचकत्वं क्रियावाचकत्वं तत्र नास्ति इति कृत्वा एतेषां धातुत्वं कथं भवेत् इति प्रश्नः अस्ति। भवति विद्युतीनां धातुत्वम् अत्र न भवितुमर्हति, क्रियावाचकत्वं धातुत्वम् इत्यर्थः स्वीकार्यते। तदा एतस्य विषये उच्यते भवतु न। अत्र एवं क्रियते यत् भाववचनः धातुः इति एतस्य स्वरूपं मन्यते। अर्थात अत्र क्रियावचनो धातुः इत्यस्य स्थाने भाववचनो धातुः इति मन्यते। भाष्यकार एतस्य वार्तिकस्य व्याख्यानं कथयति एतल्लक्षणं क्रियेत इत्यर्थः। एतदेव लक्षणं क्रियते। भावशब्दः क्रियामात्रवाची। अत्र भावशब्दः क्रियामात्रवाची इत्यस्य अत्र किं प्रमाणं वर्तते? अत्र प्राणं यस्य च भावेन भावलक्षणम् इति सूत्रे भावशब्देन क्रियायाः ज्ञानं भवति। एवं भावे घ्य इत्यत्र भाव इति पदेन क्रियायाः ज्ञानं क्रियते। अनेन प्रमाणेन ज्ञायते यत्र भावशब्दः क्रियावाचकः। फलतः भावः इत्यर्थः तु अस्ति, भवति विद्यतीनां वर्तते एव। तर्हि एतेषामपि सर्वेषां ग्रहणं स्यात्। फलतः अस्ति भवति विद्यतीनामपि धातुसंज्ञा स्यात्, पचादिनपि धातुसंज्ञा स्यात्। अत्र न कश्चन दोषः भवति। तत्र प्रश्नः भवति एतल्लक्षणस्वीकारे इत्थं ज्ञानं कथं स्यात् यत् पचादयः भावार्थकाः सन्ति? कथं पुनर्ज्ञायते भाववचनाः पचादयः? एतस्य विषये भाष्यकारः समादधाति यत् एतेषां भवतिना सामानाधिकरण्यं भवति पचति, भवति पश्यति, भवति अपाक्षेति। तेन ज्ञायते यत् पचादयः भाववचनाः वर्तन्ते इति भाष्यकारः समादधाति। एतस्य व्याख्यानं कैयटः करोति यत् भूधातोः अर्थः कः? आत्मभरण वचनः भवति हि। आत्मभरण, भरणं धारणम्, आत्मधारणानुकूल व्यापारः इति। आत्मभरणानुकूल व्यापारः आत्मधारणानुकूल विभर्ति इति भरणं। विभर्ति धारयति, वहति इत्यर्थः। अत्र अतएव आत्मभरणवचनः भवति हि। तच्च आत्मभरणं विरुद्धैकार्थ समवायै पाचकत्वादिभिः अविरुद्धार्थक समवायम्। विरुद्धैकार्थ समवायैः पाचकत्वादिभिः अविरुद्धैकार्थ समवायम् वर्तते। सर्वत्र वर्तते। कथं? तत्र उदाहरणत्वेन कथयति यथा शुक्लं रूपम् इति शुक्ले गुणे अत्र शुक्लत्वं रूपत्वं चास्ति इति शुक्लादयोः रूपवचनाः वर्तन्ते, रूपवाचकाः भवन्ति। शुक्लं रूपम् इति व्यवहारो भवति, शुक्ले गुणे इति व्यवहारो भवति। तो शुक्लत्वं रूपत्वम् अत्र धर्माः शुक्लादिषु वर्तन्ते इति शुक्लादयः रूपवचनाः। एवं पचादयः अपि तत्र भाववचनाः भवितुमर्हन्ति। आत्मभरण इत्यस्य व्याख्यानं नागेशभट्टः विदधाति। आत्मभरणं च आषष्ठात् भावविकारादनुस्यूतं सत्
प्रत्ययवेद्यम रूपम आत्मभरणम च अषष्ठात् भाव विकारात् अनिश्चितम प्रत्ययवेद्यम रूपम तच्च केवलानित्वात् पदार्थ मात्र समानाधिकरणम एवं च आश्रय पचक्रिया बोधे तत्समानाधिकरण आत्मभरणस्यापि तत्र सत्येन तद्वाचकत्वं पचादीनां यथा शुक्ले गुणे रूपत्व सत्ता मात्रेण रूपवचनम शुक्लादीनाम् एवं रूपेण अत्र प्रतिपादयति। अत्र आत्मभरणम च आषष्ठात् भाव विकारानुस्यूतो षड्विकारेषु तत्र अयमपि विकारः अयमपि विकारः आत्मभरणम् इति रूपात् तत्र वर्तते। तत्र अनुस्यूतं सत्प्रत्ययवेद्यं रूपं तस्य वर्तते। कथं केवलान्यत्वात् यतो हि सर्वे पदार्थाः स्वसत्ता विशिष्टार्थस्य बोधकाः भवन्ति। अतः आत्मधारणं रूपं इति स्वरूपं सर्वत्र अनुस्यूतं वर्तते इति कृत्वा पचादिषुपि आत्मभरणं विद्यते एव। अतएव सामानाधिकरणं भवति भवति पचति भवति पक्षति भवति अपाक्षेति एवं रूपेण सामानाधिकरणं दृश्यते। अत्र प्रश्नः भाव विषये एव जायते। एवं भूतः भावः यस्य विषये भवान् इत्थं वक्ति स भावः कः कः पुनर्भावः अयं प्रश्नः कथं सञ्जातः। एतस्मिन् विषये उच्यते यदि क्रियैव भावः तदा पक्षान्तरोपादानम् अनर्थकम् अथान्या तदा अव्याप्ति। प्रश्नः अतएव आगतः चेत् क्रियैव भावः तर्हि क्रियावचनो धातुः भाववचनो धातुः एतस्य क्रियावचनः धातुः यदा पूर्वं स्वीकृतः तर्हि पुनः भाववचनः धातुः इत्यस्य पक्षान्तरस्य उपस्थानस्य का आवश्यकता वर्तते चेत् तत्र अन्यः कश्चन अर्थः भावः वर्तते तदा पचादिषु स भावः न भवेत् अतः व्याप्ति स्यात्। तर्हि कः भावपदार्थः इति प्रश्नः। एतत् समाधानं भाष्यकारः विदधाति भवते स्वपदार्थः भवनं भावः। भवते स्वपदार्थः स्वपदार्थः नाम आत्मीय पदार्थः स्वग्रहणम् उपचरितार्थ निवृत्त्यर्थम्। अत्र स्वपदार्थ इत्यस्य व्याख्यानं कैयटः विदधाति स्वग्रहणम् उपचरितार्थ निवृत्त्यर्थ उपचरितार्थ से निवृत्त्यर्थं वर्तते। गौणोऽपि पदार्थः भवति न तु स्व व्यभिचार पदार्थः गौणो भवति किन्तु स्व इत्यनेन न भवति तस्य ग्रहणं। पदग्रहणं तत्र प्रकरणाद्यनपेक्षत्व प्रतिपादनार्थम् अर्थात् प्रकरणं विनैव तस्य अर्थस्य प्रतिपादकं भवति। अत्र अतएव एतस्य व्याख्यानं कृतं भगवता भाष्यकारेण भवनं भावः। अत्र भवति इति भावः इति नोक्तम् अन्यथा कर्तृर्थस्य प्रतीतिः स्यात्। भवनं भावः केवलं क्रियामात्रस्य प्रतीतये इत्थम् आचरितम्। इदं लक्षणं न क्वापि अव्याप्तम्। अत्र पुनः क्षेपः भवति यदि भवते स्वपदार्थः भवनं भावः तत्र विप्रतिषिद्धानां धातुसंज्ञा न प्राप्नोति। विप्रतिषिद्धानाम् एतस्य किं तात्पर्यम्? तत्र पदार्थः द्विविधः भावः अभावश्च इति वैशेषिके उल्लिखितम्।
अत्र अभावार्थकः यः धातुः तस्य धातुसंज्ञैव न स्यात्। विप्रतिषिद्धानां धातुसंज्ञा न प्राप्ता। एवं भूताः के एते धातवः के सन्ति? भेदः छेदः। विधिर्द्वैधीकरणे छिदिर्विदारणे। यतो हि यस्य सत्ता विद्यते, सत्ता स भावः, यस्य सत्ता नास्ति स अभावः। अन्यः हि भावः अन्यः अभावः, अर्थात् भावस्य विरुद्धः अभावः। अत्र विचारः भवति यत् भावः अन्यः अभावः अन्यः। आतश्च अन्यः भावः अन्यः अभावः। यो हि यस्य भावम् इच्छति स न तस्य अभावः। यस्य च अभावम् न तस्य भावः। अर्थात एकः एव कश्चन तस्य भावम् अभावं वा एक तत्र युवन् नेच्छति। पचादीनां तत्र धातुसंज्ञा न प्राप्नोति। यथा हि भवता क्रियावचने धातौ करोति न पचादीनां सामानाधिकरणं निदर्शितं न तथा भाववचने धातु निर्दिश्यते। यतो हि तत्र किं करोति पचति, किं करिष्यति पक्ष्यति, किमाकर्षीत् अपाक्षीत् एवं रूपेण करोति न सामानाधिकरणं दर्शितम्। किन्तु साम्प्रतं भूधातुना यत् सामानाधिकरणं तथा न। भवति पचति, भवति पक्ष्यति, भवति अपाक्षीत् एवं रूपेण सामानाधिकरणं दर्शितं भवति। तत्र विचार्यते यत् अत्र पचादीनां धातुसंज्ञा न प्राप्नोति। कथं? यथा क्रियावचने धातौ करोति न पचादीनां सामान्यं दर्शितं न तथा भाववचने धातु दृश्यते। करोति पचादीनां सर्वान् कालान् सर्वान् पुरुषान् सर्वाणि वचनानि अनुवर्तन्ते। अर्थात तत्र पचादीनां सर्वान् कालान् वर्तमान कालस्य अपि ज्ञानं कार्यते, भविष्यत् कालस्य अपि ज्ञानं कार्यते, भूतकालस्यापि ज्ञानं कार्यते। सर्वान् पुरुषान् अर्थात प्रथम पुरुषस्य भी ज्ञानं, द्वितीय मध्यम पुरुषस्य भी ज्ञानं, उत्तम पुरुषस्य भी ज्ञानं, सर्वाणि वचनानि एकवचनस्य द्विवचनस्य बहुवचनस्य सर्वेषां ग्रहणं भवति। किन्तु भूधातो यत् सामान्याधिकरणं दर्शितं तत्तु केवलं भवति पचति, भवति पक्ष्यति, भवति अपाक्षीत्। भवति हि पुनः वर्तमानकालं चैकत्वञ्च। वर्तमानकालस्य केवलं ग्रहणं कार्यते, एकत्वस्य ज्ञानं कार्यते, अन्येषां ज्ञानं नैव कार्यते। तर्हि कथं भवितुमर्हति? एतस्य तात्पर्यं तत्र किं भवते? प्रदीपकारः एतस्य विचारं तत्र विदधाति। नहि भवति भविष्यति पक्ष्यति अभूत अपाक्षीत् भवतः पचतः भवन्ति पचन्ति एवं रूपेण तत्र सामान्यधिकरणं नैव दर्शितम् इत्यर्थः। अतः अत्र कश्चन विचारः करणीयः। भाष्यकारः एतस्मिन् विषये प्रश्नं विदधाति। का तर्हि वाचो युक्तिः?
अर्थात भवद्दृष्ट्या कीदृशः वाक्प्रयोगः करणीयः। वाचयुक्तिना वाक्प्रयोगः पचति भवति पचति भवति पक्ष्यति भवति अपाक्षीति इति। अर्थात यत् अयं वाक्यप्रयोगः वर्तते भवति पचति भवति पक्ष्यति भवति अपाक्षीति, तो अयं वाक्यप्रयोगः यः वर्तते तस्य किं मूलं किं सम्बन्धि मूलकेयं वाचयुक्तिः वाक्यप्रयोगः इति अत्र वर्तते इत्यस्य प्रश्नः भवति। एतस्य उत्तरं भाष्यकारः वदति एषैषा वाचयुक्तिः पचादयः क्रियाः भवति क्रियायाः कर्तृ भवन्ति। तात्पर्यं किं वर्तते यत् पचादयः क्रियाः भवति क्रियायाः कर्त्र्यः भवन्ति एवं तात्पर्यम्। क्रियापि क्रियायाः कर्त्र्यः भवन्ति इत्यर्थः। अनेन ज्ञायते पचादयः अर्थात अत्र भवति पचति इत्यादि विषये साध्य साधन भाव संबंधः न तो सामान्य विशेष भाव संबंधः। अत्र प्रश्नः भवति यद्यपि अन्यत्र कथितं वर्तते तिङभीतः भावः क्रिया समवायं न गच्छति न हि भवति पठति पचति इति, तदा पचादयः क्रिया भवति क्रियायाः कर्तृ भवन्ति इति विरुद्ध कथनं भवेत्। तत्रोच्यते कैयटः एतस्य समाधानं विदधाति कर्तृकर्म भावेन क्रिया आख्यातवाच्य क्रियया संबध्यते एव। कर्तृकर्म भावेन क्रिया आख्यातवाच्य क्रिया संबध्यते एव इति कथ्यते। अतएव भवति पचति पश्य मृगो धावति एवं रूपेण व्यवहारः दृश्यते। एतस्मिन् विषये तत्र भाष्यकारः प्रतिपादयति यद्यपि तावत् एतत् शक्यते वक्तुं यत्र अन्या चान्या च क्रिया यत्र खलु सैव क्रिया तत्र कथं भवेदपि भवेत् स्यादपि स्यात्। अर्थात इत्थं वक्तुं शक्यते यत् भिन्ना भिन्ना क्रिया यत्र वर्तते तत्र पचादयः क्रिया भवति क्रियायाः कर्त्र्यः भवन्ति, किन्तु यत्र एकैव क्रिया वर्तते द्वारद्वयम् उच्चरिता वर्तते तत्र किं समाधानं स्यात्। कथं तत्र यथा भवेदिति भवेदपि भवेत् स्यादपि स्यात्। अत्र भवेत् भवेत् इति भूधातुः एव तत्र लिङ्लकारस्य प्रयोगः। एवं स्यादपि स्यात् तत्रापि असधातोः प्रयोगः। तत्र कथम् अत्र समाधानं भवेत्। एतस्मिन् विषये भाष्यकारः समाधानाति अत्रापि अन्यस्त्वम् अस्ति। अत्रापि भेदः वर्तते। अन्यत्वमस्ति नाम भेदः वर्तते। कुतः भेदः उच्यते कालभेदात् साधनभेदाच्च। अत्र कालभेदोऽपि वर्तते साधनभेदोऽपि वर्तते। कथम् अत्र कालभेदः कथं च साधनभेदः। अत्र उच्यते एकस्य अत्र भवतेः भवति साधनं सर्वकालश्च प्रत्यय। एकस्य अत्र भवतेः भवति। अत्र भवतेः भवति इत्यस्य किं तात्पर्यम्। साधनं सर्वकालस्य प्रत्यय। अत्र अपरस्य बाह्यं साधनं वर्तमानकालस्य प्रत्यय। यावत् अत्रापि अन्यत्वम् अस्ति पचादयः क्रियाः भवति क्रियायाः कर्तृ भवति। अर्थात् अत्र एकः यः भवेत् भवेत् इत्यत्र तत्र भवतेः भवति
अर्थात एकः भवति भूधातुः तत्र साधनत्वेन वर्तते, एकस्य कर्तृत्वेन वर्तते, एकस्य तत्र क्रियात्वेन वर्तते। अतएव एकस्य अत्र भवतेः भवति साधनं सर्वकालस्य प्रत्यय। अत्र साधनं भवति सर्वकालस्य प्रत्यय, सर्वेषु कालेषु तत्र प्रत्यय, केवलं वर्तमानकाले प्रत्ययः नास्ति। अर्थात् एवमेव अपरस्य बाह्यं साधनम्, अपरस्य साधनं तत्र बाह्यं भवति, आभ्यन्तरं नास्ति। तत्र वर्तमानकालस्य प्रत्ययः वर्तमानकाले वर्तते। तो यावता अत्रापि अन्यत्वम् अस्ति, यथा अत्र अन्यत्वं दर्शितं तथा पचादि विषयेपि वर्तते। पचादयः क्रियाः भौतिकक्रियायाः कर्ता भवन्ति इति वक्तुं शक्यते। एवं रूपेण अत्र किञ्चित् समाधानं भगवता भाष्यकारेण दर्श्यते। एतस्य विषये अपरोपि विचारः वर्तते। अस्तु अयं कर्तृसाधना भवति इति भावः यदा, तर्हि का हानि भवति इति भावः इति भवनं भावः इति भवतः कथनं भवति इति भावः इत्यपि स्यात्। उच्यते यत्र प्रश्नः भवति किं कृतं भवति, अर्थात् भवति इति भावः इत्यस्य कथनस्य कः आशयः, अनेन किं साधयितुम् इच्छति भवान्। यतो हि इत्थं स्वीकारे विपरीतसिद्धानां धातु संज्ञा भवति, विपरीतसाधनात् विभिन्नार्थानां तत्र धातु संज्ञा भविष्यति, भेदादयोऽपि भवन्ति, अतः तेषामपि धातु संज्ञा स्यात्। अत्र प्रश्नः भवति भवेद् विपरीतसिद्धानां धातु संज्ञा सिद्धा स्यात्, प्रातिपदिकानामपि तु प्राप्नोति, यथा वृक्षः वृक्षः एतेषामपि धातु संज्ञा प्राप्नोति, अतिव्याप्ति दोषः स्यात्। प्रश्नः भवति किं कारणं, कथम् अत्र स्यात्। एतान्यपि भवन्ति, वृक्षाः अपि भवन्ति, अतः वृक्षशब्दादपि वृक्षशब्दस्यापि वृक्षशब्दस्यापि तत्र धातु संज्ञा भवेत्। फलतः तत्र भवति इति भावः एषा व्युत्पत्तिः उचिता नास्ति। तत्र भाष्यकारः समाददाति एवं तर्हि कर्म साधना भाव्यते इति भावः, अर्थात् कर्मणि अत्र प्रत्ययः क्रियते, गय प्रत्ययः भाव्यते इति भावः। क्रिया चैव हि भाव्यते, अतः क्रिया भाव्यते। स्वभाव सिद्धं तु द्रव्यं, द्रव्यं स्वभाव सिद्धं भवति, क्रिया भाव्यते, अतः द्रव्यवाचकस्य तत्र धातु संज्ञा न भविष्यति। यया च क्रिया भाव्यते तस्य धातु संज्ञा भविष्यति, अतः अत्र दोषः न भवति। अत्रापि तावत् शंका भवितुमर्हति, एवमपि भवेत् केषाञ्चित् न स्यात् यानि न भाव्यन्ते, यानि न भाव्यन्ते केचन तेषां तर्हि धातु संज्ञा न स्यात्। ये तु एते संबंध शब्दाः तेषां प्राप्नोति, यथा माता पिता भ्राता, एते तत्र तत् संबंधं एते भावयन्ति, तर्हि एतेषां धातु संज्ञा स्यात्। सर्वथा वयं प्रातिपदिक पर्युदाशान् न मुच्चामहे, अर्थात एवं रूपेण स्वीकारे सर्वथा वयं प्रातिपदिक पर्युदाशान् तत्र अस्माकं मोचनं न भवितुमर्हति, अत्र दोषः स्यादेव। तदा उच्यते पठिष्यति हि आचार्याः भुवादिपाठः प्रातिपदिकाणवयत्यनिवृत्त्यर्थः। भाष्यकारः अत्र स्वयमेव अग्रे पठिष्यति, पठिष्यति तु आचार्यः। अत्र आचार्य इति पदेन अत्र भूवादयो धातवः इति सूत्रं गृह्यते। आचार्यः भुवादिपाठः किमर्थः वर्तते, प्रातिपदिक आणवयत्यादि निवृत्त्यर्थः वर्तते। यावता पठिष्यति पचादयः
तदा क्रियाः भौतिक्रियायाः कर्तृ भवन्ति अस्त्वयं कर्तृसाधनः भवति इति भावः। तर्हि भवति इति भावः इति स्वीकरणीयं वा? तदा उच्यते किं वक्तव्यमेतत् एतत् स्वीकरणीयम् उच्यते नहीं न स्वीकरणीयम्। तर्हि यदा न स्वीक्रियते तदा कथं तस्य ज्ञानं स्यात्, कथम् अनुच्यमानं गंस्यते? तदा उच्यते एतेनैव अभिहितं सूत्रेण, अर्थात् सूत्रेणैव एतस्य सर्वस्य विचारस्य संपूर्ति भवितुमर्हति। कथम्? एतेनैव सूत्रेण भूवादयो धातुः। कथम्? नेदम् आदिग्रहणं वदेः अयम् औणादिकः इय कर्तृसाधना भुवं वदन्तीति भूवादयः। अर्थात् तत्र आदि शब्दः नास्ति अत्र, अपितु अत्र वदेः अयम् औणादिकः इय कर्तृकः। अत्र वद धातोः अत्र औणादिक इय प्रत्ययः वर्तते। भुवं वदन्तीति भूवादयः। यदा इय प्रत्ययः भवति तदा अतुधायति सूत्रेण तत्र उभधा दीर्घे सति वादि इति रूपं स्वीक्रियते। तो भूवादि इति रूपं जायते। भुवं वदन्ति इति भूवादयः। एवं रूपेण एतस्य व्याख्यानं कर्तुं शक्यते, तदा कश्चन दोषः न भवति। एवं अत्र विचारः भाष्यकारेण अत्र प्रकटितः। अत्र भूयान् विचारः, यतोहि अद्य किञ्चित् कार्यान्तरं वर्तते, अतः तस्मिन्नेव समये तत्र विचारं समापयामि। सर्वेभ्यो नमः। जयतु भारतं, जयतु संस्कृतम्।